श्रीपटुपनैरव ब्रह्मकवचम् श्रीशाय नमः। श्री उमामहेश्वराभ्यां नमः। श्री गुरुवे नमः। श्री भैरवाय नमः। श्रीदेवी उवाच नमः। श्रीदेवी उवाच भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामयि। प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वचः श्रुत्वा प्रास्यातिशयं प्रभुः उवाच वचनं तत्र देवदेवो महेश्वरः। ईश्वर उवाच पट्टं कवचं दिव्यं शृणु मत्प्राणवल्लभे। चण्डिका तन्त्र सर्वस्वं पटुकस्य विशेषतः। तत्र मन्त्राद्यक्षरं तु वासुदेवस्वरूपकं। शङ्खवर्णद्वयो ब्रह्मा पटुकश्चन्द्रशेखरः। आपदुद्धारणो देवो भैरव परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्ग प्रसिद्धये। कामदं विद्यालज्जा बीजं च सिद्धिदं वटुकायति विज्ञेयं महापातकनाशनम्। आपदुद्धारणाय विद्वापदुद्धारणं नृणां गुरुद्वयं महेशानि मोहने परिकीर्तितम्। वटुकाय महेशानि स्तम्भने परिकीर्तितम्। लज्जा बीजं तथा विद्यान्मुक्तिदं परिकीर्तितम्। द्वाविंशत्यक्षरो मन्त्रः क्रमेण जगदीश्वरी। ह्रीं पटुकाय आपदुद्धारणाय कुरु पटुकाय ह्री इति मन्त्रः सदा जप्यः सर्वापद्विनिवृत्तये। कवचस्यास्य मन्त्रस्य ऋषिर्ब्रह्मा प्रकीर्तितः। अनुष्टुप् छन्दसि प्रोक्तं देवता पटुको विभुः। ह्रीं बीजं शक्तिरूपं जहु बीजं कीलकं स्मृतम्। शिरो मे पातु पटुको भैरवः परिकीर्तितः। फालं पातु महादेव चक्षुषी पातु चन्द्रमा। कर्णो मे पातु शङ्करः नासिका पातु सर्वदा। वक्त्रं पातु महादेव जिह्वा मे पातु सर्वदा। कण्ठं पातु महेशाननः सकलतौ पातु गणाधिपः। भुजौ पातु महावीर्यः करौ पातु करालयः। हृदयं पातु विश्वात्मा नाभिं पातु गणाधिपः। कटिं पातु जगद्धाता ऊरु मे पातु भैरवः। तथा जानुनी पातु सर्वात्मा गुल्फौ पातु गणाधिपः। पादौ मे पातु सर्वेशः सर्वाङ्गं पातु सर्वदा। इदं पटुक भैरवस्य कवचं परमाद्भुतम्। त्रिसन्ध्यं यः पठेन्नित्यं स सर्वं विजयी भवेत्। सर्वशत्रु